ஸ்ரீ விஷ்ணு சஹஸ்ரநாம ஸ்தோத்திரம் 13, 14, 15 சந்தை. ருத்ரோ பஹுஷிரா பப்ருர் ருத்ரோ பஹுஷிரா பப்ருர் ருத்ரோ பஹுஷிரா பப்ருர் விஸ்வயோனிஷுச்சிஸ்ரவாஹ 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 अमृतशाश्वतस्थाणुर् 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 वरारोहो महातपाः वरारोहो महातपाः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुः सर्वगः सर्वविद्भानुः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः विश्वक्सेनो जनार्दनः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदो वेदविदव्यङ्गो वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः वेदाङ्गो वेदवित्कविः वेदाङ्गो वेदवित्कविः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो लोकाध्यक्षः धर्माध्यक्षकृताकृतः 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 चतुरात्मा चतुर्व्यूहः चतुरात्मा चतुर्व्यूहः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः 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 लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः श्री विष्णु सहस्रनाम स्तोत्रम 16, 17, 18 सन्दै. भ्राजिष्णुर्भोजनं भोक्ता भ्राजिष्णुर्भोजनं भोक्ता भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः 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 अनघो विजयो जेता अनघो विजयो जेता अनघो विजयो जेता विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः उपेन्द्रो वामनः प्रांशुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अमोघः शुचिरूर्जितः अमोघः शुचिरूर्जितः
अतीन्द्रः संग्रहः सर्गो अतीन्द्रः संग्रहः सर्गो अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः धृतात्मा नियमो यमः धृतात्मा नियमो यमः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वेद्यो वैद्यः सदा योगी वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः वीरः माधवो मधुः वीरः माधवो मधुः अतीन्द्रियो महामायो अतीन्द्रियो महामायो अतीन्द्रियो महामायो महोत्साहो महाबलः महोत्साहो महाबलः महोत्साहो महाबलः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः శ్రీ విష్ణు సహస్రనామ స్తోత్రం 19, 20, 21 సందే महाबुद्धिर्महावीर्यो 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 महाशक्तिर्महाद्युतिः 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 अनिर्देश्य वपुः श्रीमान् अनिर्देश्य वपुः श्रीमान् अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृत अमेयात्मा महाद्रिधृत अमेयात्मा महाद्रिधृत महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृत महेश्वासो महीभर्ता महेश्वासो महीभर्ता महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः श्रीनिवासः सतां गतिः श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो अनिरुद्धः सुरानन्दो अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः गोविन्दो गोविदाम्पतिः गोविन्दो गोविदाम्पतिः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः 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 सुपर्णो भुजगोत्तमः सुपर्णो भुजगोत्तमः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः हिरण्यनाभः सुतपाः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः पद्मनाभः प्रजापतिः पद्मनाभः प्रजापतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृत
महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः।